मां वाचमभ्युक्तां हिमकृतिं प्राणाम् आपाद कर्मस्तापाद यः अस्माभिः शशस इति एते तस्य जी शक्ति सदा स्मृतः एषः वर्गयोः संकोचायितं दरस्य यत् जागृति एतेषाम् एव दक्षि अनयोः हकार ळकारः जी वर्तित्वं हकारस्य डक्वर्तित्वेन और अनयोः हकारः अभ्यां उभयोः भावः कूटाक्षरे निर्दिश्यते तच् गुरुः गम्यं रस्यम् इति प्रोक्तं शिवानन्दनाथेन। जी इदानीं श्रीकन्वयः चतुर्दशारयोः अन्यून्य विसर्गबिन्दुः यरलव षकार इति अन्वयः कथं भवति इत्यपि मीमांसितम्। इदानीं भगवत्याः यथा तस्मात् एव जननी अशेष मातृकाभिः आवृता भगवती परम तस्मात् परैव जननी समुपासनीयाः इति कारणैः साधारण विग्रहात्मकं पंचतन्मात्र साध्य तदत्र न भवति किन्तु संदर्भानुसारेणैव भगवत्याः संकोचपूर्ति परिसीम पदोभयार्थः संकोचपूर्तिपरिसीम पदोभयार्थः मध्यनिलया त्रिपुरेश्वरी सा श्रीचक्रमध्यनिलया त्रिपुरेश्वरी सा श्रीचक्रस्य अधिष्ठात्री देवी मध्ये यस्याः निलयः निवासः सा त्रिपुरेश्वरी कीदृशी संकोचपूर्ति परिसीम पदोभयार्थः संकोचस्य सीमा कृतेः सीमा उभयार्था या भगवती सा त्रिपुरेश्वरी श्रीचक्रस्य बिन्दुस्थानम् अलङ्करोति। त्रेधा विसर्गपदमेक पदं च त्रेधा विसर्गपदमेकविधं पदं च दोस्तुरीयमिति बाहुचतुष्टयाढ्या दोस्तुरीयमिति बाहुचतुष्टयाढ्या। इदानीं या बिन्दुः भगवती त्रिपुरसुन्दरी वर्तते त्रिपुरेश्वरी तस्याः अत्र निदानं विसर्गः विसर्गस्य त्रेधा पदम् एकविधं पदं च त्रेधा विसर्गस्य पदम् और एकः भगवत्याः पदम् कुन्दोः तुरीयमिति बाहु चतुष्टयाढ्या। भगवत्याः दो एकपद और विसर्गात्मकायाः विमर्श शक्तिः त्रिकोणावच्छिन्न त्रिविधं पदम् एवं यद्भवति त्रिकोणबिन्दु इति श्लेषः तेन चतुर्बिन्दुभिः भगवत्याः बाहुचतुष्टयं परिकल्प्यते। यत्र उपकरणम् अवश्य टीका पठ्य त्रिपुरेश्वर्याः न तथैव तथा चतुष्टयसङ्केतम् आयुधचतुष्टयसङ्केतम् आदौ बाहुचतुष्टयम्
अथ त्रिपुरेश्वर्याः सुषुप्ति प्रजा तुर्यलक्षण सकल चक्रार्थ स्वरूपिण्याः यत्र ध्वनिः सम्यक् न आयाति तत्र श्रूयते किम् ब्रेक भवति संचरणः सम्यक् न श्रूयते। स्व स्पीकर् इति नामधेय आफ् करिष्यति केवलं यदानीं वार्तालापः भवति तदानीं मम क्रियते। मम ध्वनिः आयाति आयाति आयाति। आयाति। अच्छा, तो इतः अग्रे पठ्यतां रामसलाईजी। अत्र त्रिपुरेश्वर्याः सुषुप्ति स्वप्न जागरण तुरीय लक्षण सकल चक्रार्थ रूपिण्याः स्वरूपिण्याः दशा चतुष्टयमेव अंग चतुष्टयमिति तद्विभागमाह त्रेधा इत्यादि। त्रिधा त्रिविधम विसर्ग पदम भेद पदम भेदस्तु सुसुप्त भेद स्वप्न भेद जागर रूपम बिंदो रेक विधम पदम तुर्य रूपम। अत्र च यद्यपि अभेद जागत स्वप्न सुसुप्ति रूपेण त्रैविध्यम संभवति तथापि तस्य त्रैविध्यस्य भेद प्रतियोगितोपाधिवशात् स्फुरत्ता न तु पारमार्थेनेति तुर्यस्य अभेद पदस्य ऐक्यविध्यमेवेति। बाहु चतुष्टयाढ्या इत्युक्त दशा चतुष्टयोपलक्षणेन बाहु चतुष्टयेन आढ्यायाः संपन्नायाः त्रिपुरेश्वर्याः सांप्रदायिको योऽयं बाहु चतुष्टय संकेतः सोऽयं दशा चतुष्टयांगत्वोपलक्षणं न तु पारमार्थिकः इति। सद्गुरु कटाक्ष अपित सर्व संशयस्य भाग्यवतो जीवनस्य एकवेद्यं महारहस्यमिति सांप्रदायिक प्रवादः। त्रैविध्यम् अत्र प्रोक्तं विसर्गस्य पारमार्थिकम् अस्ति किन्तु भेदप्रतियोगित्वोपाधिवशात् स्फुरता। यत् त्रैविध्यं प्रोक्तं विसर्गस्य तत् त्रैविध्यं पारमार्थिकं नास्ति किन्तु अभेदस्य प्रतियोगित्वात् एव अभेदः नाम अग्रे ये बिंदु इत्यस्य ऐक्यं भवति बिंदु इति विपेक्षया यत् अद्वैतं विवक्षितम् अभेदं विवक्षितं तस्य प्रतियोगित्वेनैव त्रिधात्मकत्वं परमार्थतः तन्नास्ति इति एतावता मीमांसिका। बाहुचतुष्टयमपि जागृत्यादि अवस्थायाः साक्षात् संकेतः। भगवत्याः जागृत सुषुप्त परिकल्पित दक्ष वाम इत्यादि टीकायां केचन दक्ष वाम इति पाठभेदः दक्ष बाहु इति अपि पाठभेदः वर्तते। अच्छा। तस्य बाहु इति पाठस्य येन समन्वयः जायते। अन्यथा पार्श्वयोः तत्र पार्श्व इत्यनेन बाहूनामपि उपलक्षणं भवत्येव आपाततः। अग्रे कथयति बाहुचतुष्टयाढ्याः इत्युक्तदशा चतुष्टयोपलक्षणेन बाहु चतुष्टयेन अढ्यायाः सम्पन्नायाः त्रिपुरेश्वर्याः साम्प्रदायिको योऽयं बाहुचतुष्टयसङ्केतः। इदानीं बहूनि सन्ति केषाञ्चित् मते पाशाङ्कुशेक्षव केषाञ्चित् दक्षिणादः करक्रमः इति आसाद्यते केषाञ्चित् मते ऊर्ध्वबाहुद्वयोः पाशाङ्कुशौ वामे वामहस्ते धनुः दक्षहस्ते बाणानि केषाञ्चित् मते विपर्ययः भवति। एवं तत्तत् सम्प्रदायानुरोधेन भगवत्याः बाहूनाम् और बाहूनां निदानं प्रतीकम् और बाहूनां च यथा दुर्वाससः मते अधस्तनीयः बाहुयुगले धनुर्बाणः अस्य क्रियाशक्तिं विशिंशति। वामोर्ध्वबाहे पाशः क्रिया इच्छाशक्तिः और अंकुशः ज्ञानशक्तिः। अत्र अस्मिन् क्रमे अस्मिन् मात्रिकाचक्रविवेकक्रमे बाहुचतुष्टयसङ्केतः स्वयं दशाचतुष्टयाङ्गत्वोपलक्षणं न तु पारमार्थिक। ये अत्र उपलक्षणम् और पारमार्थिक इत्यनयोर्भेदः विद्यते। पारमार्थिकः भवति यत् सदैव तादृशम् एव तावत् स्यात्
और यत् केवलं प्रक्रियादशायां यत् भवति चतुष्टयाङ्गत्वोपलक्षणं भवति केवलं यत् चित्तादि आधानाय एवं भावनीयम् पारमार्थिक इति सद्गुरुकटा न तु परमार्थिक इति सद्गुरुकटाक्षक्षयितसर्वसंशयस्य तत्र अवस्थितानां त्रिश्रीणाम् अवस्थानाम् अपि परमार्थतः नास्ति किमपि तेन तुरीयेण तुरीयम् अपेक्षा एतासु अवस्थासु एवमेव भवति अन्यथा ग्रहणम् अग्रहण एतेषु भवति यद्वा सदाशिवेश्वरशुद्धिविद्या मायेय प्राकृत पार्थिव प्राकृत मायेय अंडसंबंधात् एतेषामपि यावत् चितेराधानं न भवति तावत् पृथक् काचित् सत्ता नास्ति तथैव परमार्थतः भगवती प्रोक्तम् एका सती भगवती परमार्थतोति परमार्थतः भगवत्या एकमेव रूपं भवति परमार्थतः इति सद्गुरुकटाक्षक्षयितसर्वसंशयस्य एतावता बिन्दुस्थानः यदि कश्चित् शङ्का यस्य कस्यापि स्यात् तस्य बिन्दवे स्थाने गतिर्न भवति तो कटाक्षक्षयित क्षपित सर्वसंशयस्य भाग्यवतो जीवनस्य एकवेद्यं महारहस्यम् इति साम्प्रदायिकप्रवादः येषां मातृकाचक्रविवेकवतां कश्चित् सम्प्रदायः इदानीं अविच्छिन्नतया वरीवर्ति न वा इति न जाने किन्तु अस्य सादृश्यं तन्त्रागमेषु लभ्यते मन्त्रजपादवदि पञ्चावस्थानां चिन्तनं करणीयं भवति अवस्थापञ्चकस्य जी सतीशाजी तथैव तया एवमेव तथैवमेव बाहुचतुष्टयेन सह प्रस्फुटं व्युत्पादयति एतावता चतुर्णां बाहूनां रहस्यं कृतम् इदानीं चतुर्षु बाहुषु यत् आयुधानि धार्यन्ते भगवत्याः तेषाम् इदानीं वर्णनं भविष्यति सौषुप्तजाग्रदबहिः पदजागरेषु सौषुप्तजाग्रदबहिः पदजागरेषु तोयक्षमानिलमयेषु अकलात्मशक्त्या आत्ते चवर्गमय स्वगुणेक्षु चापम् आत्ते चवर्गमयेक्षु चापा पेक्षुपाश पुष्पेषु पाश निगृहीत चित्ता त्रिबाहु पुष्पेषु पाश निगृहीत चित्ता त्रिबाहु अत्र बाहुचतुष्टये बाहुभ्यां बाहुषु बाहूनां सौषुप्त जागृत अपहिपद जागरेषु सुषुप्ति जागृत स्वप्न इत्यादि एतेषां शक्तयः पृथ्वी अप तेजु वायु आकाश इत्याकारकाः शक्तयः सन्ति कलात्मशक्त्याः चतुर्विधा शक्तयः सन्ति तमेव द्वितीयं भवति आत्ते चवर्गमय स्वगुणेक्षु चाप चवर्गमयः इक्षुचापः भवति पुष्पेक्षुचाप पुष्प इक्षु पुष्पेषु पाश निगृहीतचिता त्रिबाहु त्रिश्रीणां बाहूनां आत्ते चवर्गः अत्र इक्षुचापः पुष्पमाणाः और पाश अनेन त्रिबाहूनां वर्णनं जातम् अकलात्मकशक्त्या अकार लकाराभ्यां शक्त्या चैत्यात्मिका अत्र टीकापठने सुष्ठुतया प्रस्फुरिष्यते चैत्यातिपश्विभव जडितैकबाहु एतावता त्रि अस्यन्वयः भविष्यति सौषुप्त जागृत अबहिपद जागरेषु तोयक्षमानिलमयेषु अकलात्मशक्त्या अकार लकार
अकार ककार लकार इति शक्तिभ्यां जागृतादि अवस्थानां और पृथिव्यादि तत्वानां ग्रहणं भवति। एवं मयि भगवती आते चवर्गमय स्वगुणेषु चापं स्वगुणैः धर्मैः पृथिव्याः शब्दादिपञ्चकं रूपं तेषां स्वगुणैः पृथिव्यादीनां गुणैः इक्षुचापं चवर्गमय स्वगुणेक्षुचापं पुष्पेक्षुपाशनिगृहीत चिता त्रिबाहु। एवं बाहुत्रयाणाम् अत्र निदानं कस्मिन् हस्ते किं किम् अस्ति च वर्णनं प्रतीकं प्रोक्तम्। अस्य पठ्यतां तथैवमेव बाहुचतुष्टयसङ्केतं सौषुप्ते इत्यादि। आज सतीशा जी जी स्वामिनाथ पठ्यते पठ्यते। सौषुप्ति इत्यादि सौषुप्तं सुषुप्तिः जाग्रत् जागरः अबहिः पदं जागरस्वप्नः सुषुप्ति जागरस्वप्नेषु तोयक्षमा निलमयेषु जल पृथ्वी वायुरूपेषु। अच्छा, तोयक्षमा अनिलमयेषु जल पृथ्वी वायुरूपेषु। सुषुप्तिः जडत्वात् जलरूपा जाग्रत् संकोचरूपत्वेन कठिनत्वात् पृथ्वीरूपं स्वप्नः वायुपर्याय मनोविलासत्वात् वायुरूपः। क्रमेण एतासु दशासु अकलात्मशक्त्या अकार अकार लकाररूपया शक्त्या चैत्यात्मिकया पृथ्वीरूपया इति भावः। पृथिव्या एव अत्यन्तकठिनस्वरूपायाः परमचैतन्य अन्तरे अकला इत्यनेन ककार लकार वर्ज्यः बीजम् अर्थात् तुरीयस्वरः तस्यापि अत्र संकेतः विद्यते। जी, पृथिव्या एव अत्यन्तकठिनत्वरूपायाः परमचैत्यत्वात् किंविधया शक्त्या आत्ते चवर्ग यम स्वगुणेषु चाप पुष्पेषु पाश निगृहीत चिता सुषुप्ति जागृत स्वप्नेषु क्रमेण आत्तैः परिगृहीतैः इकार चवर्ग यकारमयैः स्वगुणैः स्वकीयधर्मैः भूतपञ्चकाधिष्ठात्रभूतायाः पृथिव्याः शब्दादिपञ्चकं खलु धर्मरूपं नियमेन तदाश्रितत्वात् एतैरेव शब्दादिभिः सुप्त्यादिदशात्रये प्राप्त औल्बण्य तारतम्यमयैः अतएव सुषुप्तौ औल्बण्यं भवति बन्धनं। जी, अच्छा। अतएव सुषुप्तौ इक्षुचापमिति संकेतितैः जलमयत्वेन मधुरत्वाच्च जीवस्वरूप अवर्जकत्वाच्च जागृति प्रवृद्धभेदैः प्रस्फुट पंचरूपैः वशीकरणमात्र व्यापारवत्तया कुसुमबाणा इति संकेतितैः स्वप्ने किञ्चिदुच्छूनदशायां वायुरूपत्वात् वात्यावत् ब्राह्मण व्यापारेण भेदाभेद भ्रांतिजननेन पाशयित संकेतितैः एवं इकार चवर्ग यकारमयैः प्रतिपाद्याः शब्दादयः एव इक्षुचाप पुष्पबाण पाशत्वेन संकेतिताः। तैः एवं भूतैः साधनैः निगृहीता बद्धा आवृता चित् जीवस्वरूपिणी चितिः यया तया पृथिव्या शक्त्या त्रिबाहुः बाहुत्रयवती एवं चैत्यात्मिकया शक्त्यैव सुप्त्यादि दशात्रयाधिष्ठात्री त्रिपुरेश्वर्याः बाहुत्रयम् तदाश्रितं शब्दादिपञ्चकमेव तत्तद्दशा व्यवस्थित स्वरूपविशेषं सत् इक्षुचापादि आयुधत्रयमिति महोपदेशः। एवं बन्धकं बाहुत्रयं तदायुधत्रयसहितं विदुपाद्य
मोचकं मोचकं चतुर्थं तदायुधेन सह व्युत्पादयति तुर्य इत्यादि त्रिस्त्रीणां वर्णनं विधाय इदानीं चतुर्थबाहुः देव्याः चतुर्थबाहुः इति तुर्येऽग्निधाम तुर्येऽग्निधामनि हचिता ससृणे प्रणुन्ना सूर्ये अग्निधाम निहचिता ससृणिं प्रणुन्नः चैत्यातिपाश विभजडत्वजैकबाहु चैत्यातिपश्विभजडत्वरुजैकबाहुः एवं चतुर्विभाव्य चतुर्दशांगा एवं चतुर्भुज विभाव्य चतुर्दशांगा श्मात्मांगिनी जयति मध्यपदेति तुर्या पाशेन रुजः चैत्ये अतिरिक्ते पशूनां यत् जडत्वं भवति तम् अपनुदति नुन्न तेन नाशयित्वा एकबाहु तं रुजं नाशयति एवं चतुर्भुज विभाव्य चतुर्दशांगा एवं चतुर्दश विभाव्य चतुर्दशा अंगानि सन्ति तथा आहत्य चक्रे चतुर्दश आवरणानि अपि सन्ति चतुर्दश अंगानामपि पुरा वर्णनम् आगतः यद्वा चतुर्दशार्चक्रे सर्वसंक्षोभणम् आरभ्य और सर्वसिद्धि सर्वसंपत्प्रदा सर्वसिद्धि सर्व किं भवति सर्वोन्मादी सर्वासाधनी सर्वसंपत्तिपूर्णी सर्वमन्त्रमयी शरद्वन्द्वक्षयङ्करी इत्यन्तानां चतुर्दशानां दिव्याः अंगानां यः क्षमात्माङ्गिनी षकार मकारे मकार यस्य आत्मा तादृशी मध्यपदे तुरीया भगवती जयति इत्यस्य पदसंगतिः गजः इभः अपि चैत्याति पशु इभ यस्मिन् दशायां चैत्यम् अतिरिच्यते तादृशं यः इभ नाम जडत्व श्रेणिः पाशः भवति अंकुशः भवति रामसुलाई जी जी स्वामीपदा श्रेणिः पाशः भवति अंकुशः भवति श्रेणी स्वामीपदा अंकुशः एव श्रेणी अंकुशः अंकुशे जी जी तो यस्मिन् पशोः इव हस्ति प्रकृतिकाः पशोः यत्र चैत्यातिरिक्तदशायां यत् पशोः यथा अंकुशस्य इव हस्तिसम्बन्धः इव रुजैकबाहु चतुर्थः बाहु भवति तत् प्रणुन्नरुजः इति अति पदसंगतिर्भवति रुजः रोगः चैत्यातिरिक्त एव रोगः तस्मिन् कीदृशः रोगः यत्र अतिरिक्तचैत्यदशायां जडत्वं भवति तो जडत्वरूपी अतिरिक्तस्य पशोः पशुत्व रूपी रुज एकेन बाहुना अपह्नवती प्रणुन्न अपहृतं यया सा एवं चतुर्भुज विभाव्य चतुर्दशांगा एकेन क्षमात्मांगिनी एवं चतुर्भुजा मध्यपदेपि तुर्या मध्यपदेपि
प्रसर अर्थात चैत्यातिरिक्त पदे चित अतिरिक्त पदे उभयोः सामरस्यात्मके पदे सा चतुर्षु पदेषु पदे सा तुर्या भगवती भवति त्रिपुरेशानी इति एतावता स्पष्टं जातम्। इदानीं पठ्यताम् तुर्य इत्यादि अग्निधाम्नि तुर्य अग्निधाम्नि अग्निस्वरूपे चिद्व्याप्ति स्थानत्वादिति भावः तुर्ये चतुर्दशायां पारिशेष्यात् तुर्यमिति तस्मात् आकाशस्वरूपमिति वेदितव्यं हचिता। हाँ जी, तमाकाशस्वरूपमिति वेदितव्यं हकार प्रतिपाद्यया चिता ससणि इत्यादि आत्मिका भगवती तया चिता तृतीया चिति चिति इत्यस्य तृतीया चिता। जी जी, ससणि इत्यादि सकार रूपेण सणिना अंकुशेन प्रणुन्नः चैत्यमेवाति पशुर्महापशुः अत्येव महापशुत्वात् इभो गजः तस्य जडत्वं चिद्वितरेकेण स्फुरणं तदेव रोगः यया तया इति हचिद्विशेषणमेतत्। यथा महापशुर्गजः खल्वंकुशेन बोध्यते चैत्यमपि तथा सकार रूपेण सदाशिव विमर्शेन बोध्यते चिदेक रूपतां प्राप्यत इति। सकार रूपस्य अंकुश संकेतोपपत्तिः अभेद विसर्गः सकारो हकारात्मिकायाः संविभक्त्या अंगत्वात् धर्म इति तदायुधत्वं तस्य। एवं सकारांकुशभृता हसाकार शक्त्या एक बाहुमती एवं चतुर्भुजं विभाव्य चतुर्दशांगा चतुर्भुजैः विभाव्यानि चतस्रो दशा एव अंगानि यस्याः साक्षात् आत्मांगिनी छकार मकार जी जी साक्षात् आत्मांगिनी छकार मकार संश्लिष्ट रूपा अंगिनी छकार मकाराभ्यामेव दशा चतुष्टयम् अधिष्ठितमिति तदुभय संसृष्टिः अंगित्वं त्रिपुरेश्वर्याः प्राणस्वरूपरूपतेति सम्यगुत्पत्तिः निर्विकल्पपदस्य तुर्यस्य माध्यमिकत्वेन अधिष्ठातृतया छकारो बीजभूतः विकल्पपदस्य सुषुप्त्यादि दशात्रयात्मनो माध्यमिकत्वेन मकारो बीजभूतः तदुभय संसृष्टिरेव सर्वमूलत्वात् तुर्यातीत स्वभाव इति समुपदिशति मध्यपदेति तुर्येति। एतस्यैव जी एतस्यैव पदस्य सर्वोत्कृष्टता जयतीति शब्देन उन्मीलिता। ननु पंचभूतानि पंचामनाया देवस्य पंचमुखानि इति दशाभिः अपि पंचभिर्भवितव्यं सुषुप्त्यादिभिः पंचभिर्दशाभिरङ्गैरुपलक्षितः। तथा च चतुर्दशांगा इत्यत्र चतुर्दश इति न गणनीयं तर्हि ततस्रः दशाः अङ्गानि यस्याः इति चतुर्दशांगा इति कर्तव्यम्। दशा इत्यपि समीचीनं चतुर्दशा अङ्गा इत्यपि समीचीनं यतो हि पुरा द्वित्रिः एतेषु किं नाम खण्डेषु चतुर्दशारस्य एव प्राधान्यत्वं प्रतिपादितम् अस्ति। चतुर्दशाः चतुर्णां दशानां इत्यपि समीचीनं टीका वृत्तिकारेण यथा प्रोक्तं तच्च समीचीनम् अस्माकं पक्षापि समीचीनं। चतुर्दशांगा चतुर्भुजैः विभाव्यानि चतस्रो दशा
चतुर्दशा इति समीचीनं भवति समासः। चतुर्णां दशानां समाहारः द्विगुः। अत्र द्विगुः समासः भवति न वा? जी बहुत तुम्हारा तीसरा हम चतुर्दशा। अक्षरा जी हाँ जी तर्हि तु वही चत्वारः दशाः इति चतुर्दशा। एव अङ्गानि यस्याः। चतस्रः दशा इति चतुर्दशा बहुत तुम्हारा चतस्रः दशा इति चतुर्दशा इति। चतुर्दशाङ्गा चतुः दशा अङ्गानि यस्याः सा। श्रवण जी जी अग्रिमं पठ्यताम्। सुप्तिप्रभृत्युदितचैत्रं ये किं जातं ये मध्यमपदे प्रभृत्युदितचैत्यबीजं मुदस्य जागत्प्रभृतिचिन्निमज्जनं यत् तुर्यं जाग्रत पद प्रभृति चिद विनिमज्जनम यत तुर्यं पदं च खलु तत्र सुषुप्तिभागो तुर्यम पदम च खलु मया तत्र शिववपोस्तदभति तर्तुर्यम् यश्चिन्मय शिव वपो तदति वतुर्यम अतीव तुर्यम् अतीत तुर्यम् इति विवक्षया। सुषुप्ति प्रवृत्ति उदित चैत्य विजृंभितस्य यत् जागत पद प्रवृत्ति चित् विनिमज्जनं भवति यत् विनिमज्जनं भवति तत् तुर्यं पदम्। तुर्यं पद तुर्यं पदं तत्सुषुप्तिः यश्चिन्मयः शिववपुः तदतीव तुर्यं। यश्चिन्मयः यः शिववपुः तत्तुर्यातीतं। तुर्यं द्विखण्डमभवस्य जघन्यभावो मूर्धाति तुर्यं क्षमध्यम्। तुर्यं दैत्य निमज्जनं यत्र भवति चेत् तत् अतीव तुर्यम् अर्थात् तुर्यातीतम्। अतीत तुर्यं तुर्यातीत भगः अस्य सूत्रस्य विषयं पठ्यते। दशामात्र सूत्र पूर्वसूत्रा यत् पुरा प्रोक्तं दशामात्रसूत्रे यत् चतुर्दशाङ्गी इति तत्र दशानां परत्वेन अस्य अभिप्रायः नास्ति इति अग्रे वक्ष्यते। ननु एवं श्रूयते? जी किन्तु मन्दं श्रूयते। अभिमतस्य तुर्यातीतस्वभावस्य श्राङ्गसमवाय एव युक्तः। स तु एकदेशनियत क्षकारमकार संस्कृति सन्निवेश औचित्यम् इति न मन्तव्यम्। पुनः अस्य पूर्वार्धं श्लोकसम्बन्धः एकवारं पुनः अवलोकनीयः। एतन्मतानुसारेण ये कुतः पठ्यते सुप्तिप्रभृति इति जातम्। सुप्तिप्रभृति सतीशा जी जी स्वामिनाथ जी दशामारभ्य
उदितस्य सुप्तदशामारभ्य उदितस्य चैत्य विजृंभितस्य जागृत पद प्रभृति जागृत पदमारभ्य यच्चिद विनिमज्जनम चिन्मयतावभासः तत्खलु तुल्यं पदम। सुसुप्ति स्वप्न जागृत क्रमेण उन्मीलितस्य भेदावभासस्य जागृत स्वप्न सुसुप्ति क्रमेण योऽयम् अभेदावभासः तत्खल्लो अभेदावभासानं तुर्यदशा इति। तस्यां दशायां तस्यां दशा दशायां यश्चिन्मयसुप्तिभागः स्वप्नयोः चिन्तावसानान्तरं सम्भाव्यमानचिन्मयी भूतरूपो स्तम्भः खलु स्वभावे सतीशा जी भवता पठ्यते भवतां ये अत्र किञ्चित् व्यवधानं जायते। जी स्वामिनः पठ्यते जी। असौ खलु अतीत तुर्यं तुर्यातीत स्वभावं शिववपुः शिवस्य शिरोरूपं वपुः चिन्मयौ जागृत स्वप्नौ शिवस्य जघन्यं वपुः चिन्मयी सुषुप्तिः तस्य शिरःपदम् इति वेदितव्यम् इति भावः। एतदुक्तं भवति येषां चतस्र एव दशाः इति मतं चिन्मय सुषुप्तिः अतीततुर्यम् अत्युत्तीर्णतुरीयम् इति व्यपदेशाङ्गीकारेण तुर्ये एव अन्तर्भावः। तेषां तुर्यातीतं नाम न अन्य नान्या पृथक् दशा चिन्मय सुषुप्तेः तुर्यातीतत्वसंभावना विषयस्य तुर्ये एव अन्तर्भावात्। अतः तुर्यातीतस्वभावः सर्वदशा समवायरूपः न दशामात्रः किन्तु सर्वदशाधिष्ठाता। एतन्मतानुसारेण क्षकार मकारः समवायः सर्वदशाधिष्ठात्रभूतस्य तुर्यातीतस्वभावत्वम् अंगित्वाभिप्रायेण उक्तम्। दशामात्रपरत्वे नेति पूर्वसूत्राभिप्रायः। तनु एवं च अंगिपरत्वेन अभिमतस्य तुर्यातीतस्वभावस्य सर्वदशांगसमवाय एव युक्तः स तु एकदेशनियत क्षकार मकार संसृष्टि सन्निवेश औचित्यम् इति न मन्तव्यम्। यथा शरीरेण सर्वशरीरसमवायतोपि शरीरैकदेशे हृदयकमले सन्निवेशाङ्गीकाराः तथा सर्वदशा समवायवतः एव तुर्यातीते स्वभावस्य क्षकार मकार संसृष्टिरूप मध्यचक्रसन्निवेशः युज्यते एव इति निरवध्यम्। येषां पुनर्मते तुर्यातीतं चिन्मयसुषुप्तिपरं पञ्चमी दशा एव तेषां मते क्षकार मकार संसृष्टिरूपं पदं सर्वदशा समवेतं महातत्त्वमेव त्रिपरेश्वरी प्राणपर्यायम् इति व्यत्यययोगः। अतीत तुर्यं शिव वपुरिति पूर्वसूत्रे सामान्योक्तं विशेषेण व्युत्पादयति। तुर्यं द्विखण्डमवस्य जघन्यभागो तुर्यं द्विखण्डमवस्य जगन्यभागो मूर्धातितुर्यमनयोरनुभोः क्षमध्यम् मूर्धातितुर्यमनयोरनुभुः क्षमध्यम् जाग्रतुशिरासपनशुक्तिजघन्यभागो जाग्रच्छिरा स्वप्नसुषुप्तिजगन्यभागो प्राणकः पशुरसौ विपरीतबोधः प्राणकः पशुरसौ विपरीतबोधः। अतीततुर्यं शिव वपुरिति पूर्वसूत्रे सामान्योक्तं विशेषेण व्युत्पादयति। तुर्यातीतम् एव शिवस्य वपुः शरीरम् इति इदानीं विशेषरूपेण व्युत्पादयति। तुर्यं द्विखण्डमभवस्य जघन्यभागो द्विखण्डं तुर्यं तुर्यातीतं भवस्य जघन्यभागः मकारः मूर्धातितुर्यमनयोरनुभूः क्षमध्यम्। मूर्धा
अतितुर्यं क्षकारः मध्यम मकारः जघन्यः क्षकारः मध्यमभागः जागृतशिरः स्वपन सुषुप्ति जघन्यभागः एवं शिवस्य भवति। प्राणकः शिवस्य प्राणः पशुरसौ विपरीतबोधः। अस्य यत् विपरीतं भवति मकार अर्थात् सुषुप्ति और जागृतस्य विलोमेन यत् भवति तत् पशोः व्यापारः भवति भेदोन्मोक्षात्। महात्मा पशु प्रकृतिरेव यथा निकीर्णः। अस्य वृत्तिं पठ्यते। तुर्यमित्यादि द्विखण्डं खण्डद्वयोपलक्षितम् अभेदजागृत स्वप्नरूपमिति भावः। तुर्यम् अभवस्य शिवस्य जगन्यभागः अतितुर्यम् अभेदसुषुप्तिरूपं तुर्यं तुर्यदशाभागः मूर्धाशिरः अभवस्य इति सम्बध्यते। शिवस्य निर्विकल्पप्रधानत्वात् विकल्प अप्राधान्याच्च इति भावः। अनयोः अप्रधानप्रधानाङ्गयोः अप्रधानप्रधानाङ्गयोः क्ष मध्यम शकाररूपं मध्यम अनुभूः प्राणस्थानं जघन्यशिरोरूपयोः अङ्गयोः मध्यस्थाने कंठे खलु प्राणस्थितिः इति भावः। उभयाधिष्ठातुः उभयमध्यस्थितिः उपपन्नेति तात्पर्यम्। शिवप्रसंगेन जीवस्यापि अंगविवेकमाह जागर्शिरो यस्य जागर्शिराः स्वपन सुप्ति जगन्यभागः स्वपनं स्वप्नः स्वपन सुषुप्तिः जगन्यभागः यस्य असौ विपरीतबोधः शिवाद् विपरीतज्ञानः पशुः विकल्पप्राधान्यात् निर्विकल्प अप्राधान्याच्च पशोः शिवाद् वैपरीत्यम्। एवं विधः पशुः म प्राणकः उभयाङ्गमध्यवर्ती यो मकारः स एव पशोः प्राणस्थानम् इति पूर्ववद् विवेकः। भेद संसार प्रवृत्तिन्या प्रकृत्या यथा मकार रूपः पशुवदधः भेद संसार प्रवृत्तिन्यां प्रकृत्या तथा क्षपार रूपस्यापि शिवस्य बन्धः संभाव्यते। तत्कथं नियतबन्धं क्षकार सामरस्यां वास्यत्वेन अंगीकृत्याः मात्मेति। महात्मा पशु प्रकृतिरेव महात्मा पशु प्रकृतिरेव तया निकीर्णो आत्मा पिचित् प्रकृतिरेव निवृत्तिरूपा। आत्मा पिचित् प्रकृतिरेव निवृत्तिरूपा। इत्थं द्विधा प्रकृतिविश्रमभूः क्षकारः इत्थं द्विधा प्रकृतिविश्रमभूः क्षकारः शम्भोः परः परत एव भवेत् प्रकृत्याः। शम्भुः परः परत एव भवेत् प्रकृत्या। मकारात्मा पशु प्रकृतिरेव तया निकीर्णो। तया प्रकृति मकारः अपि पशु एव यतो हि प्रकृत्यां अकारात्मा प्रकृतिरेव निवृत्तिरूपा। अकारात्मा चित् सा च प्रकृतिरूपा। मकार हकारयोः प्रकृत्यात्मकत्वं प्रोक्तम्। इत्थं द्विधा प्रकृतिविश्रमभूः क्षकारः। क्षकारः उभयोः हकारेपि मकारेपि मकारेपि प्रकृतेः क्षकारस्य विश्रामः और हकारेपि विश्रामः भवति। शम्भोः परत एव शम्भोः परः परत एव भवेत् प्रकृत्याः। तो यत् प्रकृत्यां यः यस्मिन् विश्रमति स ततः अतीतः भवितव्यः। कथं जी एवं शिवः शम्भोः परः परत एव प्रकृत्याः परत परः एव भवति। शम्भोः प्रकृत्यातीतः भवति इति एतावता अस्मिन् संकेतितम्। अस्य वृत्तिं पठ्यताम्। जी मात्मेति महात्मा मकारस्वरूपः। पशुः जीवः प्रकृतिरेव तत्र हेतुमाह तया निगीर्णः इति प्रकृत्या ग्रस्तत्वात्
प्रकृत्युत्तीर्णः तदुत्तीर्णः इति भावः। हात्मापि चित् हकाररूपिणी चित् निवृत्तिरूपा प्रकृतिरेव तदनुषंग नैयत्यात् इत्यभिप्रायः। षकारस्तु इत्थं द्विधा प्रकृतिविश्रमभूः इत्थम् उक्तमर्यादया द्विधा निरूपिण्याः प्रवृत्तिनिवृत्तिरूपिण्याः प्रकृतेः विश्रमस्थानभूः विश्रमस्थानं शुद्धान्तर्मुखत्वेन संसारत्वे कला स्पृष्टत्वात् प्रकृत्यनावृतः किन्तु प्रकृतेः स्वयं आवरकम् इत्यभिप्रायः। अतएव क्षकारः परः शम्भुः प्रकृत्याः परतः एव न तु तदन्तः पतितः अतः नित्ययुक्तः क्षकारः। अस्यैव यद् बहिरूपं हकारः यच्च अन्तर्बहिरूपं मकारः तयोरेव प्रकृतिपारतन्त्रेण प्रकृतित्वं न तु क्षकारस्य अन्तः तस्य उपास्यत्वं युज्यते एव इति तात्पर्यः। कारस्य मकार प्रतियोगितया विकल्पगन्धो दुर्निवारः अशुद्ध निर्विकल्पं परमतत्त्वं तदेव उपास्यम् इति ये मन्यन्ते तदा क्षेपाय आह। चित् सुषुप्ति पदमेव यथा कैवल्याद्वैतिनः भवन्ति कैवल्याद्वैतिनः चित् सुषुप्ति पदमेव परमं तत्त्वम् इति तेषां मतम् अस्ति। तदेव उपास्यम् इति ये मन्यन्ते तदाक्षेपाय आह तेषां मतम् अत्र निरसितम्। यद्वा शिवः क्ष इहमप्रतियोगी भावात् यद्वा शिवः क्ष इहमप्रतियोगी भावात् सौषुप्तमेव परशम्भुपदं चिदात्मा सौषुप्तमेव परशम्भुपदं चिदात्मा यच्चक्रमध्यपदता तदधीशता च यच्चक्रमध्यपदता तदधीशता च शम्भो तदस्य सदेश्यार्च्यभावात् सदेश्य शम्भो सदेश्य गुणगन्धितार्च्यभावात् गुणगन्धितयार्च्यभावात् अर्च्यभावात् शम्भोः तदस्य सदेश्य गुणगन्धितया कथं गुणगन्धिता यतो हि अर्च्यभावः। यद्वा शिवः अथ वैकल्पिकेन प्रोक्तं यद्वा शिवः क्षय्यमप्रतियोगी भावः मकार इति प्रतियोगी भावः पुरा तु प्रोक्तं शिवः प्रकृत्यातीतः अकारस्थानीय प्रकृतेरपि तस्मिन्नपि विश्रमति क्षकारेपि विश्रमति स्वयं च प्रकृतेः परतः। इदानीं मतान्तरम् उपस्थापयति सौषुप्तमेव परशम्भुपदं चिदात्मा। सौषुप्तिः कैवल्याद्वैतिनां भवति यत् सुषुप्तिरेव परशम्भुपदं। सुषुप्तिः बौद्धानां सुषुप्तिसाक्षी न भवति एतेषां सुषुप्तिसाक्षिः सुषुप्तौ एव अन्तर्लीनम्। अतएव तेषां यच्चक्रमध्यगतपदता तदधीशता च मध्यगते तदधीशता च शम्भोः चक्रमध्यपदता चक्रस्य मध्ये अवस्थितिः यत् तस्य चक्रेश्वरत्वं शम्भो यद्भवति सदेश्य गुणगन्धितार्च्यभावात् तस्य गुणगन्धितया सदेश्यत्वात् और अर्च्यभावात् एवं भवति। मतान्तरं सांप्रदायिकी शंभो चक्र मध्य स्थिति सांप्रदायिकी इति समर्थयति विवेकः। चंद्राग्निभुक् शशिभुग शुगप शशिभुगग्निरथ समस्वम आनुपति पद इदं तृतयं स्वरादौ। अच्छा अस्य वृत्तिं किञ्चित् जवेन पठ्यतां। यद्वा इति म प्रतियोगित्वात् म प्रतियोगी भावात् मकारस्य जीव प्रतिपादकस्य प्रतियोगी भावात् अन्योन्य व्यापक भाव संसर्गात् क्षकारः शिवः न तु परमशिवः विकल्पगन्धनैयत्यादिति भावः चिदात्मा चिन्मयं सुषुप्तपदं सुषुप्तिरेव
परशंभुपदं परशिवतत्त्वं यद्वा यद्वेति पक्षान्तरे अस्मिन् पक्षे चित्सुषुप्तावपि विकल्प अत्यन्तोच्छेदो दुष्प्रतिपादः साधिते विकल्पात्यन्तोच्छेदे पर्यन्ततो जडत्वं प्रसज्जेत जडस्य च नोपास्यत्वम् अतः विकल्पपदे वा गन्धपदे वा तत्त्वमुपास्यम् इति षकारस्य चक्रमध्यस्थित्या विभाव्येन चक्राधिष्ठातृत्वेन उपास्यत्वं स्फुटीभूतमिति समाधत्ते यच्चक्रमध्यपदता इत्यादि षकारस्य शम्भोः चक्रमध्यपदत्ता सांप्रदायिकी चक्रस्य मध्यप्रतिष्ठा तत्प्रतिबोधिता तदधीशता चक्राधीशता च तदेतस्य शम्भोः गुणगन्धितया हेतुना सिद्धिः एते अन्तर्भाव्यात् अर्चनीयत्वात् उपपाद्यते इति शेषः गुणगन्धाधानेन अर्चनीयो न तु निर्गुणः इति प्रतिपत्तिरेव षकारस्य शम्भोः चक्रमध्यस्थितिः सांप्रदायिकी इति समर्थयति इति विवेकः। अथ पुनः आवर्तमानाभिः दशाभिरेव तिथिभिः कालो व्यवस्थाप्यते। तत्र लिखितं कालस्य परिणामावलोकनं कालस्य परिणामावलोकनं पंचदश नित्या भावनोपनिषदादौ तस्य अग्रे श्वः प्रसङ्गः चलिष्यति। जी सर। ओम स्तुमस्त्वां वाहिमुकुन्देन्दुरुचिषां कदम्बमालां विप्राणामापादतललम्बिनीं ये फालिकां व्यासरं रविन्दुशुक्रां